भूतस्य मे गत्यस्य मे मधुस्य मे सत्यस्य मे सत्यस्य मे कृतिस्य मे विशिष्ट मे जैत्रञ्च महोदितञ्च मे जजेन गणपतामने मे राय मे पुष्टञ्च मे पुष्टिष मे विपुज मे पर्वत मे परन्तमे परन्तमे मे कोयवञ्च मे चितञ्च मे नञ्च मे चक्षुष मे जजेन गणपताम विदञ्च मे वेदञ्च मे भूतञ्च मे भग्यश्च मे सुगञ्च मे सत्यञ्च मे रितश्च मे हृदयश्च मे गणपतिञ्च मे गणपतिश्च मे सुमतिश्च मे सुमतिश्च मे जजेन गणपताम वीरश्च मे यवास मे माकाश मे जगास मे मुर्गास मे गलवास मे प्रियंगस मे नमस मे श्यामाकाश मे निवारास मे गौतमास मे मधुरास मे जजेन गणपताम अस्माच्च। ओम ओम भुव ओम स्वाहा। ओम भुव ओम भुव ओम स्वाहा। नोत्तरत्रमन्योतोतिगवे नमः। अभयमयोतते नमः। जाते पुरुषवादनोर्घोरापकासनिधेन समासन्दमयागिरिसन्नावसाक्षे जामिकों गिरिसन्द सर्वदेव शिवां गिरितां मनुषुब्रह्मण्यगतस्वेन स्वादवागिरिचा समदवशे चतान धर्म सुमनासद नमो हिरण्यवसन्नेति। सागपदे नमो नमो वृक्षेभ्यो वृक्षेभ्यो पदे नमो नमो सपञ्जराय नमो श्रीदेवतीनां पदे नमो नमो केशव विपदिनां पुष्टानां पदे नमो पुरुषाय व्याधिनां पदे नमो नमो भवसे तेजसां पदे नमो रुद्राय तायिने चित्राणां पदे नमो सुताय देवनानां पदे नमो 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 रौताय सर्वदेवक्षाणां पदे नमो भवदेव शक्तिदापदीनां पदे नमो नमो त्रिदेवाणिदाय कक्षाणां पदे नमो भोगाय देवतीनां पदे नमो नमो कषाय व्याप्तसुतानां पदे नमो नमः शयमानि व्याधिनां वादिनां पदे नमो नमो निगगणे कहुवाय पदे नमो नमो नित्यप्रतिरां पदे नमो नमो नित्यप्रतिरां पदे नमो निगगणे।